हरिः ओम्। इदानीम् आचार्य चतुर्थ सप्तार्धस्य छात्राणां कृते प्रथम पत्रं पाठ्यते। प्रथम पत्रे सिद्धान्त तत्व विवेकस्य त्रिप्रश्नाधिकारः पाठ्यक्रमे निर्धारितः अस्ति। तत्र त्रिप्रश्नाधिकारे भवन्तः एकवारं पुनरावृत्तिं कुर्वन्तः सन्ति। तत्र पुनरावृत्तिक्रमे इतः पूर्वं दिगंश अक्षांश नतांश उन्नतांश लक्षणं भवद्भिः पठितम्। इदानीं पदानुरोधेन रविज्ञानं तथा जिनाधिकाक्षदेशे छायातः पदज्ञानं पठिष्यते। तत्र आचार्यः कमलाकर भट्टः पदानुरोधेन रविज्ञानं प्रतिपादयन् लिखति यत् आद्यं पदं चेत् भुज एव भानुः। आद्यं पदं चेत् भुज एव भानुः पदे द्वितीये तु तदून षड्भम्। रसान्वितं स्यात्तु पदे तृतीये चक्रच्युतं स्याच्च पदे चतुर्थे। तत्र गृहं संशोध्य मंदोच्चा तथा शीघ्राद् विशोध्य च शेषं केंद्रं पदं गेयम्। माने गृह मंदोच्चयोः अंतरं मंद केंद्रम अग्रह शीघ्रोच्चयोः अंतरं शीघ्र केंद्रं भवति इति जानन्त्येव भवन्तः। तत्र कथ्यते यत् आद्यं पदं तत्र यदि चेत् पदज्ञानम् अस्ति तदा रविज्ञानं कथं भवितुमर्हति। तत्र आद्यं पदं चेत् भुज एव भानुः। यदि आद्यं पदं स्यात् अर्थात् उच्चग्रहयोः अन्तरं यत् केन्द्राख्यं भवति केन्द्रं भवति तेन तस्य केन्द्रस्य दर्शनेन इदं ज्ञातं भवति यत् ग्रहः रविर्वा कस्मिन् पदे अस्ति इति। यथा राशित्रयात् अल्पं यदि रास्यादिकं केन्द्रस्य रास्यादिकम् अस्ति एतावता किं ज्ञायते यत् प्रथमे पदे अस्ति। राशित्रयात् ऊर्ध्वं किन्तु षड्राशितः न्यूनं भवति तदा द्वितीये पदे। चेत् षड्राशितः अधिकं किन्तु 10 राशितः न्यूनं भवति तदा तृतीये पदे। ग्रहः अस्ति रविरस्ति इति ज्ञेयं। पुनः नवराशितः अधिकं यदि केन्द्रं भवति किन्तु 12 राशितः अल्पं नवराशितः अधिकं भवति तदा चतुर्थे पदे अस्ति इति तु जानन्त्येव भवन्तः। तत्र यदि चेत् केन्द्रं दृष्ट्वा पदज्ञानं जातं यः कस्मिन् पदे अस्ति। यदि चेत् आद्यं पदम् अस्ति तदा कथ्यते यत् भानुः एव भुजः। भुज एव भानुः तदा भुजः एव भानुः सूर्यस्य रास्यादिकं ज्ञेयम्। प्रथमे पदे यदि केन्द्रं प्रथमे पदे अस्ति तदा किं ज्ञायते भुजः यः अस्ति स भुजः एव भानोः रास्यादिकः अवगन्तव्यः। अस्तु यदि चेत द्वितीये पदे अर्थात
उच्च ग्रहान्तरं यदि राशित्रयात् अधिकम् अस्ति एतेन किं ज्ञातं यत् द्वितीये पदे केन्द्रम् अस्ति। तत्र द्वितीये पदे केन्द्रे सति भुजः अस्माकं पार्श्वे अस्ति, भुज साधनम् अस्माभिः कृतं, तत्कथयति पदे द्वितीये तु तदून षड्भम् अर्थात भुजोन षड्भम्। अतः पदे द्वितीये पदे यदि ग्रहः अस्ति, रविः अस्ति, तदा तदून षड्भम् अर्थात तेन ऊनितं षड्भम् अर्थात षड् राशितः भुजं विशोध्य यत् अवशिष्यते स भानु रविरास्यादिकं रवेः रास्यादिमानं भवति। एवं तृतीये पदे अर्थात मंद उच्चग्रहांतर रूपं केन्द्रं यदि राशित्रयात् राशि षट्कात् अधिकं स्यात् किन्तु नवराश्याभ्यन्तरे अस्ति एतेन किं ज्ञायते तृतीये पदे अस्ति। तत्र तृतीये पदे कथं ज्ञातव्यं तस्य राश्यादिकं कथ्यते रसान्वितम् अर्थात षड् राशिषु भुजं संशोध्य यद् भवति तत् सूर्यस्य रासादिकं ज्ञेयम्। चक्रच्युतं स्यात् च पदे चतुर्थे चेत् चतुर्थे पदे केन्द्रं भवेत् तदा चक्रच्युतं कार्यं भुजम् अर्थात द्वादशतः भुजं विशोध्य यत् अवशिष्यते तदेव रास्यादिकं भवति सूर्यस्य। एवं पदानुरोधेन भुजज्ञानम् आचार्येण कथितम्। अथ इदानीं तदनन्तरम् अन्यः विषयः, स च विषयः अस्ति जिनाधिकाक्ष देशे छायातः पदज्ञानम्। जिनाधिकाक्ष देशे छायातः पदज्ञानम्। जिनाधिकाक्ष अर्थात चतुर्विंशतितः यस्य कस्यापि अक्षांशः यदि अधिकः भवति तदा तत्र पदज्ञानं कथं कर्तुं शक्यते अर्थात छायादर्शनेन कथं ज्ञातुं शक्यते यत् रविः कस्मिन् पदे अस्ति इति। प्रथमे पदे, द्वितीये पदे, तृतीये पदे, चतुर्थे वा पदे अस्ति इति। तदेव अत्र अर्थात एषः जिनाधिकाक्ष देशे एषः नियमः, जिनाल्पाक्ष देशे कश्चन अन्यः नियमः भवति। अतः एव पृथक्तया कथयति आचार्यः जिनाधिकाक्ष देशे छायातः पदज्ञानम्। आद्ये पदे पचयिनी पलभाल्पिका स्यात्। आद्ये पदे पचयिनी पलभाल्पिका स्यात्। छायाल्पिका भवति वृद्धिमती द्वितीये। छायाधिका भवति वृद्धिमती तृतीये। तुर्ये पुनः क्षयवती तदनल्पिका च। आद्ये पदे पचयिनी पलभाल्पिका स्यात्। आद्ये पदे यदा सूर्यः प्रथमे पदे भवति तदा किं छायायाः किं स्वरूपं भवति त अपचयिनी छाया भवति तथा पलभातः अल्पा छाया भवति, पलभातः न्यूना छाया भवति। अर्थात यदि पलभातः न्यूना छाया भवेत् तथा केवलं न्यूना नहीं तत्र न्यूना छाया अपि द्विविधा भवितुमर्हति, एका वर्धमाना एका क्षीयमाणा। यदि क्षीयमाणा प्रत्यहं क्षीयमाणा या प्रतिक्षणं क्षीयमाणा, प्रतिक्षणं नहीं प्रत्यहं अद्यतन पलभातः श्वस्तन पलभा यदि अल्पा भवति
एवं यदि दृश्यते एतेन किं ज्ञायते यत् सूर्यः आद्ये पदे अस्ति इति। आद्ये पदे पचयनी पलभाल्पिका स्यात्। पलभातः छाया पलभातः अल्पा भवेत्। ततः यत्र कुत्रस्य यस्य कस्यापि स्थानस्य स्वकीया स्वकीया पलभा भवति। अर्थात सायन में सादौ सायन तुलादौ मध्याह्न काल की जा द्वादशांगुल संकोह छाया सा पलभा भवति। सा पलभा रक्षणीया। तथा यदा इति ज्ञातव्यं भवेत् यत् सूर्यः कस्मिन् पदे अस्ति इत्यस्य ज्ञानं यदि अपेक्षितं भवेत् तदा द्वादशांगुल संकोह छायायाः द्वादशांगुल संकोह छाया द्रष्टव्या। अद्यतन छायातः स्वस्तन छाया यदि अल्पा अस्ति तथा पलभातः तु अल्पा अस्त्येव। पलभातः छाया अल्पा अस्ति किंतु अद्यतन छायातः स्वस्तन छाया ततोपि अल्पा जाता। एवं लक्षणं किं कथयति यत् पलभाल्पिका यदि अपचयनी छाया भवति। पलभातः अल्पा तथा तत्रापि अपचयनी अर्थात ह्रासमाना प्रत्यहं ह्रासमाना छाया यदि भवति तदा किम् अवगन्तव्यं कस्मिन् पदे अस्ति तत् प्रथमे पदे आद्ये पदे अस्ति इति अवगन्तव्यम्। अवगतम्। अनन्तरं कथयति अस्तु छायाल्पिका पलभातः छाया अल्पा भवेत् किंतु वृद्धिमती यदि अस्ति। अद्यतन पलभातः अद्यतन छायातः स्वस्तन छाया अधिका भवेत् तदा वृद्धिमती छाया। एतेन किं ज्ञातं भवति छायाल्पिका भवति वृद्धिमती यदि तदा द्वितीये अर्थात द्वितीये पदे माने सूर्यः अस्ति इति अवगन्तव्यम्। अवगतम्। अस्तु इदानीं पलभातः छाया अल्पा भवेत् तत्र द्विविधा स्थितिः। अधिका क्रमशः यदि वर्धमाना अस्ति क्रमशः यदि क्षीयमाणा अस्ति तदा प्रथमे पदे सा छाया अर्थात पलभातः अल्पा छाया न्यूना छाया यदि वर्धमाना अस्ति तदा द्वितीये पदे सूर्यः अस्ति इति अवगन्तव्यम्। रसान्वितं स्यात्तु पदे तृतीये। रसान्वितं स्यात्तु पदे तृतीये। नहीं ओहो उपरितनं श्लोकं पठितं तत्र तृतीया स्थितिः का छायाधिका भवति वृद्धिमती यदि तत् तृतीये छायाधिका भवति वृद्धिमती तृतीये। यदि पलभातः अधिका छाया अस्ति इतः पूर्वं तत्र परिस्थिति द्वये अपि पलभातः छाया अल्पा। इदानीं पलभातः छाया अधिका अस्ति। अत्रापि परिस्थिति द्वयं भविष्यति भवितुमर्हति। सा पलभातः अधिका या छाया सा वृद्धिमती अपि भवितुमर्हति ह्रासमती अपि भवितुमर्हति ह्रासमाना अपि छाया भवितुमर्हति सा। तदेव अत्र स्पष्टयति आचार्यः यत् छायाधिका भवति वृद्धिमती तृतीये। यदि पलभातः अधिका छाया स्यात् सा च छाया वृद्धिमती भवेत् वर्धमाना अद्यतन छायातः स्वस्तन छाया वर्धिता भवेत् अधिका भवेत् तदा तृतीये पदे ग्रहः अस्ति इति अवगन्तव्यम्। सूर्यः अस्ति इति अवगन्तव्यम्।
तुर्ये पुनः क्षयवती तदनल्पिका च। तुर्ये क्षयवती तदनल्पिका, तत् अनल्पिका या छाया अर्थात पलभातः न अल्पा अर्थात अधिका, तत् अनल्पिका छाया, अनल्पिका इति न अल्पिका इति अनल्पिका अर्थात बृहति, पलभातः बृहति छाया अस्ति किंतु क्षयवती अस्ति, क्रमशः क्षीयमाणा अस्ति, तदा तुर्ये पदे सूर्यः अस्ति इति अवगन्तव्यम्। तुर्ये पुनः क्षयवती तदनल्पिका च। एवं अत्यंतं स्पष्टतया आचार्यः कमलाकर भट्टः प्रतिपादितवान् यत् छाया दर्शनात् अवगन्तुं शक्यते यत् कस्मिन् पदे सूर्यः अस्ति इति। आद्ये पदे पचयनी पलभाल्पिका स्यात्, पलभाल्पिका छाया पलभातः न्यूना छाया, यदि अपचयनी अस्ति, उपचयनी नास्ति, अपचयनी अर्थात क्षीयमाणा अस्ति क्रमशः, तदा आद्ये पदे भवति सूर्यः, छायाल्पिका भवति वृद्धिमती, द्वितीये यदि सा पलभाल्पिका छाया यदि वृद्धिमती भवति, वर्धमाना भवति, अद्यतन छायातः स्वस्तन छाया वर्धिता भवति, तदा द्वितीये पदे सूर्यः अस्ति इति अवगन्तव्यम्। छायाधिका भवति वृद्धिमती तृतीये, छायातः अधिका माने पलभातः अधिका छाया किंतु वृद्धिमती, सा वृद्धिमती वर्धमाना अस्ति, तदा तृतीये पदे सूर्यः अस्ति इति अवगन्तव्यम्। तथा सा वृद्धिमती, सा छायाधिका, सा पलभातः अधिका छाया यदि क्षयवती अस्ति, क्षीयमाणा अस्ति, अद्यतन छायातः स्वस्तन छाया न्यूना यदि भवति, तदा तुर्ये चतुर्थे चरणे चतुर्थे पदे सूर्यः अस्ति इति अवगन्तव्यम्। इत्येव इदानीं पदानुरोधेन भुजज्ञानं तथा छायानुरोधेन दिनाधिकाक्ष देशे छायानुरोधेन पदज्ञानं भवद्भिः एकवारं पुनः पठितं। अस्तु, अद्य तावत् एतावत् पर्यन्तमेव पाठः। इदानीं प्रश्नकालः अस्ति, अतः ये केचन प्रश्नाः स्युः, मनसि जिज्ञासाः स्युः, ताः सर्वाः अपि जिज्ञासाः अत्र उपस्थापितव्याः। अस्तु, शुभं भूयात्।